व्याख्या मुद्रां करसरसिजैः पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंशभिः प्लावयन्माम् आविर्भूयाद्दनघमहिमा मानसे वागधीश। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृतशौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृतशौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्धते एतस्मिन् महाभाष्यव्याख्याने। मान्याः, साम्प्रतं महाभाष्यस्य षष्ठाध्यायस्य चतुर्थपादस्य विचारः प्रचलति। अद्य वयम् आतोलोप इति च घूमास्थागापाजहाति साम्हलि न माङ्गयोगे एतेषां सूत्राणां विषये विचारं कुर्मः। तत्रादौ काशिकानुसारेण तावत् आतोलोप इति च इति सूत्रस्य विषये विचारयामः। तत्र एवम् अस्ति तत्रस्थः विचारः। इति अजादौ आर्धातुके किंगिति च आकारान्तस्य अंगस्य लोपः भवति इति सूत्रार्थः। इति परे अजादौ आर्धातुके परे किंगिति परे च आकारान्तस्य अंगस्य लोपः भवति। यथा अत्र इट इत्यस्य उदाहरणं वर्तते पपीव पपीम। अत्र पाधातोः लिट् नकारे उत्तम पुरुष द्विवचने यत्र वस् इति आदेशः भवति, वस् इत्यस्य स्थाने तावत् प्रश्नपदानां लमः इति सूत्रेण व इति आदेशः जायते। अत्र द्वित्वाभ्यासाधिकारी सति पपा व इत्यवस्थायाम् अर्धातुकस्येड् बलादे इति सूत्रेण अर्धातुकसंज्ञायां तत्र इडागमे सति पपा इ व इति भवति। अत्र इति परे इकारः वर्तते, अतः आतोलोप इति सूत्रेण अत्र इडादौ आर्धातुके परे इ व इत्यत्र इति परे पाघटकस्य आकारस्य लोपः भवति। तेन पप इव वर्णसम्मेलने सति पपिव इति भवति। एवं कित् सार्वधातुकस्य पपतुः पपुः अत्र कित् इति कथं भवति? अतुसि इति वर्तते। तो कित्वम् एतस्य कथम् आयाति? तो किति इत्यस्य उदाहरणं पपतुः पपुः तस्सतुः तस्थुः इति अत्र कथितं वर्तते। तदरीत्या अत्र पश्यामः वयं कथम् अत्र कित्वं भवति इत्यस्य। तत्र तावत् एवमस्ति यत् पश्चिम कथयामि तावत्।
अत्र एवं भवति यतो हि अत्र एतस्मिन् स्थले पपिव तत्र पपतुः इत्यत्र अतुस् इत्यत्र कित्वं कथं भवति एतद् विषये अत्र ज्ञानम् आवश्यकं वर्तते। तद् विषये अत्र उच्यते यत् अजादावार्धातुके इति सूत्रेण अत्र कित्वं जायते। तत्र अजादीयार्थातुकम् अतुस् उस् इति भवति। अतः अत्र एतस्य आर्धातुक संज्ञा अत्र जायते। अनया रीत्या अत्र अतुस् इत्यत्र एतस्य आर्धात्वात् अत्र लोपः भवति इति काशिका ग्रन्थे विचारितं वर्तते। एवमेव अत्र गीत विषये कितः एव उदाहरणं वर्तते। गोदा कम्बलदा गां ददाति इति गोदः कम्बलं ददाति कम्बल अत्र आतोनुपसर्गे कः इति सूत्रेण क प्रत्ययः अत्र कः प्रत्ययः कित् भवति तस्मिन् परे दा घटकस्य आकारस्य लोपे सति गोदः कम्बलदः इति तेनयोः सिद्धि भवति। ङित् इत्यस्य उदाहरणं वर्तते प्रदा प्रधा इति। अत्र प्रदा प्रधा इत्यत्र अङ् प्रत्ययः वर्तते। तेन आकारस्य लोपे स्त्रीत्व विवक्षायां टापि च कृते सति प्रदा प्रधा इति रूपं जायते। आर्धातुके इत्येव इत्युक्तं कथं तु यान्ति वान्ति अत्र ङित्त्वं तु वर्तते। तत्र सार्वधातुकं ङित्त्वम् आयाति किन्तु अत्र आर्धातुकं नास्ति इति कृत्वा यान्ति वान्ति तत्र या घटकस्य वा घटकस्य आकारस्य लोपः न भवति। एवं व्यत्यरे व्यत्यले अत्र रा धातुः वर्तते। विपूर्वक अतिपूर्वक रा धातुः। अत्र रा धातोः एवं ला धातुः व्यत्यले इति ला धातुः। अत्र लङ् सति अडागमे इति अत्र इति तत्र इति इति इत्यस्य अर्थः तत्र उत्तम पुरुषायिक वचने तत्र एत्वे कृते सति अत्र तत्र लङि एवं क्षमतां तत्र अत्र व्यत्यरे व्यत्यले इति रूपं भवति इति एवं रूपेण अत्र प्रतिपादितम्। तो इत्थम् अत्र एतस्य उदाहरणं वर्तते। अचि इत्यस्य उदाहरणम्। अचि इत्यस्य उदाहरणं वर्तते ग्लायते दासीय इत्यत्र वर्तते। अचित्येव अर्थात अचि परत्वाभावात् अत्र लोपः न भवति इत्यर्थः। ग्लाय इत्यत्र यक् इति वर्तते दासीय इत्यत्र सीयुट् वर्तते अतः अत्र न भवति एवं विचार्यते। भाष्ये कीदृशः विचारः तावद् वयं पश्यामः। भाष्यकारः कथयति इड् ग्रहणं किमर्थम् इति च इत्युक्तं वर्तते। तस्य ग्रहणस्य का आवश्यकता इति तत्र प्रश्नः जायते। अत्र आतुलोपीठि च इति सूत्रे तावत् इतः पूर्वं विद्यमानं यत् सूत्रं वर्तते तत्र दीङ्गो युडचि किङित् इत्यतः किङित् इत्यस्य अनुवृत्तिर् जायते। अथ च अत्र एवमेव अत्र अपरं सूत्रं वर्तते यस्मात् आर्धातुके इत्यधिकार सूत्रं वर्तते। आर्धातुके इत्यधिकार सूत्रं तस्मात् आर्धातुके इत्यस्य अनुवृत्तिर्भवति। तेन
तत्र इति अजादौ अर्धातुके किंगिति चकारान्त किंगिति च आकारान्तस्य अंगस्य लोपो भवति इत्यर्थः तस्य संपन्नः। अत्र भाष्यकारः एवमेव प्रश्नं पूर्वं विदधाति इट् ग्रहणं किमर्थम् इट् ग्रहणं किमर्थम् इति प्रश्नः एव कथं सञ्जातः इति तावत् अत्र अस्माभिः विचारणीयम्। एतद् विषये तावत् तत्र प्रदीपकारः अतीव शोभनम् एतस्य व्याख्यानं विदधाति। तं प्रदीप ग्रन्थं वयं पश्यामः पूर्वम्। इह अचि किंगिति आर्धातुकी इति त्रयाणां प्रकृतत्वाद् विशेषण विशेष्य भावे च कामचारात् तेषाम् अन्यतमेन अनुभूत विशेषेण अननुभूत विशेषणेन वा इतः समुच्चय संभवात् अनेक पक्ष संभवः। किं तात्पर्यम्? अर्थात् अचि इत्यस्यापि अनुवृत्तिः वर्तते, किंगिति इत्यस्यापि अनुवृत्तिः वर्तते, आर्धातुकी इति अधिकारसूत्रमस्त्येव। अतः एतेषां त्रयाणाम् अत्र प्रकृतत्वात् अर्थात् तत्र एतस्मिन् प्रकरणे तेषां सत्त्वात् अत्र विशेषण विशेष भावेन अन्वयः भवति। तत्रापि कामचारात् तेषाम् अन्यतमेन अनुभूत विषयेणापि भवति, अननुभूत विषयेणापि भवति। अतएव अत्र उक्तं वर्तते अनुभूत विशेषणेन अनुभूत विशेषणेन वा इतः समुच्चय संभवात्, उभयोः समुच्चयः संभवति। अत्र अतएव अनेक पक्ष संभवः। तत्र यदि तावद् विशेषण संबंधात् प्रागेव अच इट समुच्चयेत अचा इट समुच्चयेत प्रागेव अचा समुच्चीयते तो अंगाधिकार क्षिप्त प्रत्यय विशेषणाच्चाजादौ प्रत्यये तत्र इति एवं रूपेण एतस्य अर्थः भवति। आजादौ प्रत्यये परे अत्र आकारस्य लोपः भवति। तत्र इड् ग्रहणम् अनजाद्यर्थं विज्ञायते। यत्र अनजादित्वं वर्तते तत्र एतस्य प्रयोजनं स्यात्। अजादेः इटः अजादिना प्रत्ययेन च समुच्चयाभावात्। यतो अजादिः यः प्रत्ययः अथवा इति सत्त्वात् तत्र अजादित्वस्य सत्त्वात् तत्र अजादेः इटः अजादिना प्रत्ययेन समुच्चयाभावात्। अजादेः इति इटः अजादिना प्रत्ययेन समुच्चयत्वेन। यतो हि अजादि प्रत्ययेन इटः तस्य संभवः नास्ति। यतो हि बलादि प्रत्यये परे एव तत्र इडागमः भवति, न तु अजादौ प्रत्यये परे। अतः तस्य समुच्चयः न भवितुमर्हति। तथा किंगिदार्थातुके अजादेरेव विशेषणे व्यतिष्ठेते। तत्र किंगिति अर्धातुके इति अजादेः इत्यस्य विशेषणं भवति। अर्थात् किंगिति अर्धातुके अजादौ अर्धातुके परे। एवं रूपेण तत्र प्रश्नः जायते। तेन नेटः किंगित्वाभावात् अर्धातुकत्व व्यभिचाराभावाच्च तत्र नेटः एतस्य तात्पर्यं भवति नेटः हलादेः इटः कित्वांसः। अर्थात् तत्र इटः तत्र कित्वांसत्वं तत्र नास्ति। तो किंगित्वा संभवात् आर्धातुकत्व व्यभिचाराभावाच्च ततश्च दासीय इत्यादौ आलोप प्रसंगः तत्रापि आलोपस्य प्रसंगः स्यात् इति एवं रूपेण स्थितिः वर्तते। अतएव अत्र इट् ग्रहणं कृतं वर्तते। इट् ग्रहणस्य विषये अत्र एवं भूता शंका अत्र आगता। अग्रे तावत् अथ इत्यादिना पुनः विचार्यति कैयटः यत् अजादेः प्रत्ययस्य किंगित आर्धातुकाभ्यां विशेषणाभ्यां प्राक् संबन्धः पश्चात् इटा समुच्चयः। तत्र अयम् अर्थः भवति अजादौ किंगिति आर्धातुके इति च आकारलोपः भवति। तदा इड् ग्रहणम् अनजाद्यर्थम् अकिंगिदर्थम् अनार्थधातुकं च भवति इत्येवं जायते। यदा अयम् अर्थः तस्य भवति अजादेः इटः तत्र किंगित्यार्धातुके अजादेरे विशेषणे व्यवतिष्ठेते तदा किं भवति अत्र यथा तत्र
यत अजादेः प्रत्ययसंज्ञाधातुकाभ्यां विशेषणाभ्यां प्राक् संबंधः तेन पश्चात् इटा समुच्चयः तदेतस्य अजादौ किंगितार्धातुके इति च परे आकारस्य लोपः भवति इत्यर्थः जायते। तदा इड ग्रहणम अनजाद्यर्थम भवति, अर्थात अनजादि यः प्रत्यय यथा तत्र उदाहरण तत्र पपिव इति दत्तं वर्तते, पपिवत्र वा प्रत्ययः अनजादिः भवति, तत्र इति परे भवति तत्र। एवं तदा इट ग्रहणम अनाज्यर्थम किंगितर्थम अनार्थ अकिंगितर्थम यत् किंगित नास्ति, यत्र वस् इति प्रत्ययः न तु कित् वर्तते न तु कित् वर्तते। एवमेव तत्र अनार्धातुकार्थं च, किन्तु तस्य अर्धातुक संज्ञा वर्तते, अनार्धातुकत्वं च किन्तु अर्धातुक संज्ञा भवति। तेन दासीय पपिथ इति व्यत्यरे इति सर्वत्र इति आकारस्य लोपः भवति एवं रूपेण तत्र दर्शितम्। अग्रे तावत् तत्रैव ब्रवीति कैयटः अथ किंगिता अननुभूत विशेषणेन इट समुच्चीयते। अननुभूत विशेषणे अर्थात विशेषण रहितेन किंगिता इट समुच्चीयते। तदा अचि आर्धातुके इति विशेषणद्वयम् अविशेषात् द्वौ अपि किंगितौ इटौ अपि उपनिपतीति अकिदर्थमेव इड ग्रहणम अत्र विज्ञायते। तेन पपिथ इत्यादौ आकारस्य लोपः भवति, दासीय व्यत्यरे इत्याद अनजादौ सार्वधातुके च न भवति इत्येवम् उक्तं वर्तते। अनुभूत विशेषणद्वय संबंधेन किंगितेटः समुच्चये पूर्वत् सर्वत्र इट्याल्लोप प्रसंग इति परे सर्वत्र आकारस्य लोपस्य प्रसंगः भवति इति अपरं समाधानं। तृतीयं समाधानम् अत्र एतद् विषये उच्यते। अथ तु आर्धातुकेन अननुभूत विशेषणेन इटः समुच्चयः, तेन अर्थः तस्य कथं भवति, आर्धातुके च इति च इत्यस्य सम्बन्धः भवति, तदा सार्वधातुकार्थम् इट् ग्रहणं विज्ञायते इति व्यत्यरे इत्यादौ तत्र आल्लोप प्रसंगः इति स्यात् इत्येवम् उक्तमत्र। तदा अचि किंगिति विशेषणद्वयम् आर्धातुकस्यैव भवति। अचि इत्यपि किंगित् इत्यपि आर्धातुकस्यैव विशेषणं भवति, न तु इटः विशेषणं भवति। तेन सार्वधातुकस्य किंगिति अजादौ तत्र व्यभिचारः न भवति। अनानुभूत विशेषणेन आर्धातुकेन इटः समुच्चये सर्वत्र इति आकार लोपस्य प्रसंगः जायते। तदेव अनेक पक्ष संभवात् अत्र अयं प्रश्नः उदेति इट् ग्रहणं किमर्थम् इति सम्यक्तया अत्र भाष्यग्रन्थः कैयटेन अत्र उपपादितः। अस्तु तावत् इट् ग्रहण विषये अत्र वार्तिककारः तत्र प्रयोजनं कथयति। इट् ग्रहणस्य प्रयोजनं तत्र उच्यते इट् ग्रहणम् अकिंगितार्थम्। इट् ग्रहणम् अत्र क्रियते यत्र किंचित् भिन्ने प्रत्यये परे तस्य आकारस्य लोपः स्यात्, एतदर्थम् अत्र इट् ग्रहणं कृतं वर्तते। यथा पपिथ तस्थिथ इत्यत्र अत्र थल इति वर्तते, थल इति आदेशः सिप् इत्यस्य स्थाने भवति, तो तस्य पित्वात् अत्र तत्र आर्धातुक संज्ञा तस्य न भवति, अथ च अजादित्वमपि नास्ति इति कृत्वा किंगित्वाभावात् पपा इथ तस्था इथ इत्यवस्थायाम् अत्र आत्रो लोप इति च इति सूत्रेण आकारस्य लोपे कृते वर्णसम्मेलने सति पपिव तस्थीव पपिथ तस्थिथ इति रूपद्वयं सिद्ध्यति। एतस्य विषये अग्रे तावत् भाष्यकारः कथयति सार्वधातुके चादित्यार्थातुकाधिकारात् उपसंख्यानं कर्तव्यम्। सार्वधातुके चादि तत्र तो सार्वधातुके चादित्यार्थातुकाधिकारात् उपसंख्यानं कर्तव्यम्। अर्थात सार्वधातुक स्थले आत् आदि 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 इति शब्दस्य विषये उक्तं वर्तते। अत्र दायः केवलं दाङ् पूर्वात् वा छन्दसि लुङ् लङ् लिटः इति लुङ् लटोः लुङ् लङोः अनन्तरः अत्र
दाय इति धातोः इत्यर्थः दादित्यार्थ धातुकाधिकारात्। तो तत्र उपसंख्यानं कर्तव्यं कथम ईश मूर्ज मह मित आदि आदि इति रूपं तत्र सिद्ध्यति। आङ् पूर्वक दा धातुः इत्यस्य विषये अत्र भवति। अत्र लुङ्लुगोः अन्यतरः। अत्र केचित् अत्र पदकाराः कथयन्ति आ अधि इत्यपि अवगृह्णन्ति। तो अत्र अधि इति भवति तत्र लुङ्लकारे यदा इट् प्रत्ययः अडागमः अ दा इ इति भवति। अनेन सूत्रेण अत्र आकारस्य लोपे कृते सति आदि इति भवति। आकारः अत्र उपसर्गः तेन आदि इति भवति। तो आदि इत्युक्तं वर्तते। केचिच्चैकपद्यं मन्यन्ते तेषाम् आडागमः इति पक्षः केषाञ्चित् मतं वर्तते। तत्र लुङि लेः मन्त्रे घस् वर्णस् इति सूत्रेण अत्र चिलेर् लुग् भवति। यदा तत्र लङ् लकारः अत्र आश्रियते, यतोहि आदि इति उभयत्र भवितुमर्हति। लङ् अपि भवति तत्र लुङि अपि भवितुमर्हति। तो लङ् विषये अत्र कथयति तावत् कैयटः कथयति यदा लङ् लकारः इष्यते तदा छान्दसत्वात् अत्र शपः लुग् भवति। मन्त्रे तत्र सुप्तिङो व्यत्ययो बहुलमिति सूत्रेण तत्र लुग् जायते। एवं अत्र एवं शलौ वा सति द्विर्वचन प्रकरणे छन्दस्य इति वक्तव्य इति द्विर्वचनाभावः। यदा उच्यते यदा लङ् लकारः उच्यते तर्हि अत्र शप् स्यात्। शपि सति अत्र शपः श्लौ सत्याम् अत्र द्वित्वादिकार्यं स्यात्। तर्हि कथं एतस्य सिद्धिः स्यात् आदि इति पदस्य लङ् लकारे। उच्यते अत्र श्लौ इति सति द्विर्वचन प्रकरणे छन्दसि च इति वक्तव्यम् इति अत्र द्विर्वचनस्य अभावः भवति अर्थात् द्वित्वं न भवति। सिद्धान्ते तु अस्य आर्धातुकत्वात् तत्र शपः अभावः भवति इत्येवम् अत्र चिन्तितमस्ति। तात्पर्यम् एवं जायते यत् इट् ग्रहणम् अकिङ्गित्यर्थमेव वर्तते। सार्वधातुके तस्य प्राप्तिर्नास्ति। अतः सार्वधातुके विषये तस्य प्रयोगः न भवितुमर्हति। अतः आदि इति रूपं यत् दृश्यते तत् लुङ् लकारस्य वर्तते, न तु लङ् लकारस्य। लाङ् लकारस्य अत्र अर्धातुकत्वस्य असत्वात् तत्र प्रवृत्तिर्न भवितुमर्हति इत्येवं रूपेण अत्र चिन्तितम्। अग्रे तावत् अत्रैव भाष्यकारः पूर्वं प्रश्नं विदधाति अनन्तरं तस्य समाधानं प्रस्तौति। ननु च यथैव किङ्गित् इति वर्तमाने इड् ग्रहणम् अकिङ्गिदर्थम् एवं आर्धातुके इत्यपि वर्तमाने इड् ग्रहणं सार्वधातुकार्थं भविष्यति इत्यपि चिन्तनीयं भवेत्। यथा अत्र किङ्गिति इति वर्तमाने इड् ग्रहणम् अकिङ्गिदर्थं वर्तते एवं आर्धातुके इत्यपि वर्तमाने इड् ग्रहणं सार्वधातुकार्थं भविष्यति इत्यपि अत्र वक्तुं शक्यते। चितेन न सिद्ध्यति। प्रश्नः भवति किं कारणेन न सिद्ध्यति। न हि किङ्गिता अज् विशेष्यते। अत्र किङ्गित्वेन अच् तत्र किङ्गित् इत्यनेन अच् अत्र विशेषितः न भवति। अचि भवति। अच् न भवति अचि भवति। अचि परे तत्र एवं भवति। कतरस्मिन् किङ्गिति तेन कितगिति अचि परे एवं रूपेण तत्र जायते। तेन किम् आयाति किं तर्हि अचा किङ्गित् विशेष्यते किङ्गिति भवति कतरस्मिन् अचि इति भवति अचि परे इति भवति एवं रूपेण अत्र चिन्तितम्। किं पुनः कारणम् अचा किङ्गित् विशेष्यते। अत्र अचा किङ्गित् कथं विशेष्यते तस्य कारणं किम् अस्ति वर्तते किं तत्र प्रयोजनमस्ति। भाष्यकारः कथयति यथा इडपि अधिग्रहणेन विशेष्येत। यदा तत्र अधिग्रहणेन इडपि विशेष्येत एतदर्थं किङ्गित् तत्र अचा किङ्गित् विशेष्यते। तेन किम् आयाति अस्ति चेदानीं कश्चित् इट् अनजातिः। कश्चित् इड् एवं वर्तते यः अनजातिः भवति। यदर्थः विधिः स्यात्
यथा अत्र प्रश्नः भवति कथं भूत एतत् प्रयोजनं किमस्ति अस्ति इत्याह दासीय धासीय अत्र सियुट् इति वर्तते सियुट् प्रत्ययन्तः सियुट् इति आगमः भवति तत्र दासीय इति भवति धासीय इति भवति इतः सियुटि तस्य तद्भक्तत्वात् अजातित्वा भावः भवति अत्र अजातित्वं नैव जायते प्रश्नः भवति तर्हि यादृशं समाधानं भवता प्रस्तुतं तत्समाधानं स्वीकरणीयं वा अथवा न स्वीकरणीयं तत्तर्हि उपसंख्यानं कर्तव्यं न वा कर्तव्यम् उच्यते न कर्तव्यम् आर्धत्वत्वादेव तत्र सिद्धं भवति सार्वधातुकस्य आवश्यकता न भवति प्रश्नः भवति कथम् अत्र आर्धातुकत्वं तदा उच्यते उभयता छन्दसि इति वचनात् अत्र छन्दस्य उभयता छन्दसि तत्र संज्ञाद्वयमपि सिद्ध्यति आर्धातुकत्वं भवति सार्वधातुकं भवति कदाचित् सार्वधातुकस्थलेपि आर्धातुक संज्ञा जायते इति तात्पर्यं वर्तते अन्येपि धातु प्रत्यय उभयथा छन्दसि दृश्यन्ते अन्येपि धातु प्रत्यय इत्युक्ते धातुम् उद्दिश्य विहिताः प्रत्ययाः उभयथा छन्दसि दृश्यन्ते अर्थात् साधक संज्ञकाः अपि दृश्यन्ते आर्धातुक संज्ञकाः अपि दृश्यन्ते इति एतस्य तात्पर्यं तो एवं अतीव शोभनतया एतस्य सूत्रस्य व्याख्यानं भगवता भाष्यकारेण विहितम् अग्रे तावत् सूत्रं वर्तते घूमास्था गापा जहाति साम हलि एतस्य सूत्रस्य विषये कीदृशं चिन्तनं वर्तते तावत् काशिकाग्रन्थे तद्विषये वयं चिन्तयामः पूर्वं काशिकाकारः एतस्य सूत्रस्य विषये तत्र सोदाहरणं व्याख्यानं प्रस्तौति तद्व्याख्यानं वयं पश्यामः घूमास्था गापा जहाति साम हलि इत्यत्र सूत्र विषये तस्य अर्थं कुर्वन् काशिकाकारः वदति घूसंज्ञकानाम् अङ्गानां मा स्था गा पा जहाति जहाति अर्थात् ओ हाक् त्यागे इति धातुः सा इत्यस्यापि अर्थं वर्तते इत्येतेषां हलादौ इति परतः ईकारादेशः भवति अर्थात् घूसंज्ञकः धातुः भवति दा धातुः धा धातुः एवं तत्र मा धातुः स्था धातुः गा धातुः पा धातुः हा धातुः सा धातुः एतेभ्यः धातुभ्यः हलादौ इति परे प्रत्यये परे तत्र आकारस्य स्थाने ईकारादेशः भवति यथा दीयते अत्र दा धातुः वर्तते अत्र तस्य घुसंज्ञा वर्तते तस्मात् कर्मणि प्रत्ययः लकारः तत्र त इति आदेशः एत्वे कृते दाते इति भवति सार्वधातुकीय इति यः प्रत्ययः यकः इत्यत्र केवलं यकारः अवशिष्यते तेन दायते इति जायते अत्र हलादि किञ्चित् प्रत्ययः भवति यक् इति तस्मिन् परे दा घटकस्य आकारस्थाने ईत्वं भवति अनेन सूत्रेण तेन दीयते एवं दे दीयते इत्यपि भवति दे दीयते इति रूपं यङि प्रत्यय जायते एवं धीयते यत्र कर्मणि प्रत्यय यकि परे दे धीयते इत्यत्र यङि परे भवति एवं मीयते मे मीयते तथा अत्रापि बोध्यं स्थीयते तेष्ठीयते स्थीयते इति कर्मणः प्रत्ययस्य उदाहरणं तेष्ठीयते इति यङन्तस्य उदाहरणम् एवं गीयते जे गीयते अध्यगीष्ठ अध्यगीषाताम् अध्यगीषत अत्र अधिपूर्वात् अत्र गा धातुः उदाहरणं वर्तते यतो हि अधिपूर्वक इङ् अध्ययने धातोः तत्र गा इति आदेशः भवति तस्य अत्र गादेशस्य इङः अत्र ग्रहणं भवति तेन अध्यगीष्ठ अध्यगीषाताम् अध्यगीषते भवति एवं पापाने धातुः पा तत्र धातुद्वयं पापाने इति पारक्षणे इति अत्र पापाने इत्यस्यैव ग्रहणं भवति अतएव तत्र उक्तं वर्तते सिद्धान्तकौमुद्याम् अत्र गापौ इङादेश पिबति गृह्येते इणोगालुङि इत्यत्र
यद इणादेश इत्यत्रापि ग्रहण भवति तत्रापि भवति एवं रूपेण कार्यम्। तो पीयते पे पीयते पातेरिहि ग्रहणं नास्ति। कथं? लुग् विकरणत्वात्। पायते इत्येव तस्य रूपं जायते, अर्थात् तत्र इत्थं न जायते। ओहाक् इत्यादि धातुः अपि हे हीयते जिहिते यदा कर्मणि प्रत्ययः तदा हीयते इति, यदा तत्र यङ् भवति तदा जे हीयते इति। जहातेर्हि निर्देशात् जिहातेर् ग्रहणं न भवति, अर्थात् अत्र ओहाक् त्यागे इत्यस्य विग्रहणं भवति, ओहाङ् इति धातुः ग्रहणम् अत्र न भवति। तस्य तु हायते इत्येव रूपं जायते। शोन्त कर्मणि अवसीयते अवशेषीयते अत्र धातु भवति। का धातु भवति? सा धातु। सा धातु इत्युक्ते शो अन्त कर्मणि इति धातु भवति। तत्र इत्यादिकार्ये अवसीयते इति भवति। यङ् सति अवशेषीयते इति जायते। हल इति किम्? हलादौ किन्गित् परे भवेत्। ददतुः दधुः अत्र अजादौ किन्गित् प्रत्ययः वर्तते न भवति। आतो लोपात् हि परत्वात् इत्त्वं स्यात्। आतो लोपात् हि परत्वात् अत्र इत्त्वं जायते। एतदेव हल ग्रहणम् अत्र ज्ञापकम्। अस्मिन् प्रकरणे प्रतिषेधेन असिद्धत्वं भवति। अग्रे तावत् किङ्गिति इत्यस्य उदाहरणम् अत्र दाता धाता इत्युक्तं वर्तते। किङ्गिति इत्येव अत्र धाता दाता इति दा धातोः त्रिच प्रत्ययः, न तु किङ्गित् प्रत्ययः, अतः अत्र आकारस्य लोपः न भवति इत्येवं विचारः काशिका ग्रन्थे एतस्मिन् सूत्रे समागतः। पश्यामस्तावत् एतस्मिन् विषये भाष्ये कीदृशः विचारः वर्तते। भाष्यकारः तावत् कथयति, ईत्वे वकार प्रतिषेधो घृतं घृतपावान इति दर्शनात्। अर्थात ईत्वे वकार प्रतिषेधो वक्तव्यः। तत्र ईत् विषये वकारे परे ईत्वं न भवति इति वक्तव्यम् इत्यर्थः। वकारस्य निमित्ताभावेन प्रतिषेधः वकार प्रतिषेधः इत्येव उक्तं वर्तते। इह माभूत घृतं घृतपावानः। अत्र घृतपावानः इत्यत्र घृतं पिबति इति घृतपा। तस्मात् अत्र यदा प्रत्ययः वान् इति व इति प्रत्ययः वर्तते, व परे अत्र आकारस्य लोपः न भवति, अन्यथा अत्रापि लोपः स्यात्। वकारादौ ईत्वं न भवति इत्यर्थः। इत्तात्पर्यं जायते। तथा घृतपावनः आतो मन् क्वनि वक्तव्यः इत्यनेन सूत्रेण अत्र क्वनि प्रत्ययः वर्तते घृतपूर्वक पा धातुः, तेन घृतपावानः इति रूपं जायते। ज्ञापो संज्ञा छन्दसोर्बहुलम् इति वसा शब्दस्य ह्रस्वः भवति। एवं अत्र उक्तं वर्तते। अत्र पुनः प्रश्नः जायते, यदि तर्हि वकारे प्रतिषेधः कथं धीवरी इति सिद्ध्यति? धीवरी पीवरी इत्यस्य सिद्धि कथं स्यात्? अत्र वकार प्रत्ययः वर्तते, अत्र तु इत्थं जातं। धी इत्यत्र पी इत्यत्र कथं नात्र इत्वस्य बाधः सञ्जातः इति प्रश्नः उदेति। तदा उच्यते धीवरी पीवरी इति चोक्तम्। किम् अत्र धीवरी पीवरी इति विषये पूर्वमेव अत्र चिन्तितं वर्तते, प्रतिपादितं वर्तते। प्रश्नः भवति, किं प्रतिपादितं वर्तते एतस्मिन् विषये? तदा उच्यते नैतत् ईत्वम्। अत्र ईत्वम् अस्त्येव नहि, अर्थात् अनेन सूत्रेण तत्र ईत्वं नैव जातं। किं तर्हि उच्यते, तत्र तु धी धा धातुः पा धातुः नास्ति, अपि तु ध्यै चिन्तायां प्यै इति ध्यै इति धातुः प्यै इति धातुः वर्तते। तत्र आत्वे कृते एवं तत्र संप्रसारणे दीर्घे च कृते सति धीवरी पीवरी इति रूपं सिद्ध्यति। अत्रैव अत्र भाष्यकारः कथयति, यत्र ध्याप्योरेतत् संप्रसारणमिति, अर्थात् ध्यै धातु प्यै धातु, अत्र यकारस्य संप्रसारणे दीर्घे च कृते सति
धी इति पी इति भवति तस्मात् अत्र वनि प्रत्यय कृते सति धीवरि पीवरि इति जायते। स तर्हि प्रतिषेधः वक्तव्यः किल यत् अथवा न वक्तव्यः, अर्थात् अत्र ईत्वे वकार प्रतिषेधः वक्तव्यो वा न वा वक्तव्यः इति प्रश्नः उदेति। तदा उच्यते सत् न वक्तव्यः। कथं न वक्तव्यः? अर्थात वनिपेश भविष्यति न क्वनिपिति। अर्थात अत्र यत् रूपम् अत्र दत्तं वर्तते घृतपावानः, तत्र घृतपावानः इत्यत्र पा धातोः क्वनि प्रत्ययः नास्ति, अपि तु वनि प्रत्ययः वर्तते। तो वनि प्रत्ययस्य सत्त्वात् तत्र इत्वस्य प्राप्तिरेव न स्यात् कित्वाभावात् न कश्चन दोषः भवति इत्येवं प्रतिपादितमत्र। न वक्तव्यः वनिपेव भविष्यति न क्वनिपिति। अत्र पश्यामस्तावत् प्रदीपग्रन्थम् अथ च उद्योतग्रन्थम् ग्रन्थद्वयमपि पश्यामः, यतोहि तत्र कश्चन उभयोः विचारोऽपि कश्चन नूतनः कृतः वर्तते। तद्विषये तत्र अनयोः टीकयोः अवलोकनं चिन्तनम् अस्माकं कृते आवश्यकं वर्तते। तत्र उच्यते क्वनि तु छन्दसि दृष्टानुविधित्वा विधानात् न भविष्यति। क्वनि प्रत्ययात् छन्दसि दृष्टानुविधानात्, अर्थात् छन्दसि यथा दृष्टं तथैव तत्र कल्पना भवति प्रत्ययानां, तत्र तु न भविष्यति। भाषायामपि अन्योभिः दृश्यते इति दृश्यग्रहणात् प्रयोगानुसरणार्थात् प्रयोगाभावात् पादिभ्यः नास्ति क्वनिप। अर्थात् पादि तत्र पादि इत्युक्ते पा जहाति साम इत्यत्र न भवति। तत्र घु मा स्था गा इत्यत्र तु जायते, किन्तु अत्र पा जा पा हा सा अत्र न भवति प्रवृत्ति, तात्पर्य से भवति स्वरूपम्। तो अत्र अतएव अत्र उच्यते भाषायामपि अन्योभिः दृश्यते इति दृश्यग्रहणात् प्रयोगानुसरणार्थात् प्रयोगाभावात् पादिभ्यः नास्ति क्वनिप् इति भाष्यकारस्य अभिप्रायः। तत्र वार्तिकारम्भः ज्यायान्, तत्र वार्तिकारम्भः आवश्यकः वर्तते। स्थ क च इति कोऽपि तत्र उच्यते अस्था क च इति क्विपि संस्था इत्यत्र इत्वस्य अदर्शनात् भाष्यकारं मतेन स्त्रीत्वं प्राप्नोति प्रत्ययलक्षणेन यथा अत्रणेत् इत्यत्र इमागमः भवति एवं रूपेण अत्र चिन्तितम्। अत्र भाष्यकारमतेन यदुक्तं वर्तते, भाष्यकारमतेन तु ईत्वं प्राप्नोति प्रत्ययलक्षणेन यथा अत्रणेत् इत्यत्र इमागमः इति अत्र कथितम्। एतद्विषये नागेशः कथयति यत् प्रत्ययलक्षणसूत्रस्य विध्यर्थत्वे हलादौ किङ्गिति इति वर्णस्य अप्राधान्येन आश्रयणात् अयं विचारः अत्र दर्शितः। किन्तु अत्रेदं चिन्त्यं प्रत्ययलक्षणसूत्रं नियमार्थमिति भाष्यमते अप्राप्ते। अर्थात् प्रत्ययलक्षणम् इति प्रत्ययलक्षणम् इति सूत्रं नियमार्थं वर्तते इत्थं भाष्यकारेण कुत्रापि नोक्तम्। अभी प्रत्ययलोपे प्रत्ययलक्षणम् इति तत्र परिभाषा सूत्रं वर्तते। वस्तुतस्तु क्विपि अपि इत्थं भवत्येव, अर्थात् न केवलं किं प्रत्ययपरे क्विप् प्रत्ययपरेऽपि भवति। सूत्रे हलि इत्यस्य अनजादिपरत्वात्, सूत्रे तत्र हल इत्यस्य अर्थः भवति अनजादौ परे, अतएव ध्यायते संप्रसारणम् इति वार्तिके धीर ध्यायतेर् दधातेर् वा इति भाष्यम् अत्र यत् कथितं तत्सङ्गच्छते। अग्रे तावत् संस्था इत्यत्र अम्बाम्ब इति सूत्रत्व सपि इष्ठा
तत्र च विहितं स्वरूपम् अत्र वर्तते, क्षम्यतां, तत्र अतएव अत्र वस्तुस्य क्युपि अपि ईत्वं भवत्येव, क्युप् प्रत्यय परेपि ईत्वं भवति, सूत्रे हल इत्यस्य अनजादित्व परतः, हल इत्यस्य अनजादित्वम् अर्थात् अतएव ध्यायते संप्रसारणम् इति वार्तिके धीर ध्यायतेर दधातेर्व इति भाष्य ग्रंथ तत्र संगच्छते। शंस्था, शम तिष्ठति इति संस्था, अत्र तु अम्बाम्ब इति सूत्रस्थ सब्येष्ठा इत्यत्र च बिच प्रत्ययः वर्तते, न तो तत्र किप् प्रत्ययः। चेत् क्युप् इति उच्यते तर्हि तत्सूत्रस्थ भाष्य सूत्रस्थ भाष्ये क्युप् पदेन सादृश्यात् विच इष्यते इति अत्र कैयट ग्रंथः चिन्त्यः वर्तते इत्येवम् उक्तं वर्तते। एवञ्च अत्र ध्याप्योः संप्रसारणम् इति एकदेशयुक्तिः इति वक्तुं शक्यते। तो इत्थम् एतत् सूत्रस्य विषये विचारः सञ्जातः। अपरं सूत्रं तावत् वर्तते नमाङ् योगे। एतत् सूत्रस्य विषये वयं श्वः चिन्तयामः। अत्र तु अद्य तु अत्रैव विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारतम्।